अध्यायः षष्ठोऽध्यायः ध्यानम्। ॐ नागाधीश्वरविष्टरां फणिफणोत् तंसोरुरत्नावली। ॐ नागाधीश्वरविष्टरां फणिफणोत् तंसोरुरत्नावली। भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां। भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां। मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां। मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां। मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां। सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। इत्याकर्ण्यवचो देव्या सदूतोऽमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरराट् ततः सक्रुधः प्राह दैत्यानाम् अधिपं धूम्रलोचनं। हे धूम्रलोचनाशु त्वं स्वसैन्यपरिवारितः तामानय बलाद्दुष्टां केशाकर्षणविह्वलां। तत्परित्राणदः कश्चित् यदि उत्तिष्ठते परः। तत्परित्राणदः कश्चित् यदि उत्तिष्ठते परः। सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच। तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्या सहस्राणाम् असुराणां द्रुतं ययो। स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चै प्रयाहीति मूलं शुम्भनिशुम्भयोः। न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति। ततो बलान्नयाम्यैष केशाकर्षणविह्वलां
देव्युवाच देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णैः तथा शक्ति परश्वधैः ततोद्धुतशठः कोपात् कृत्वा नादं सुभैरवम् पपाता सुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सजघान महासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केशसि तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नः बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् अन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहने नातिकोपिना श्रुत्वा तमसुरं देव्या निहितं धूम्रलोचनं बलं च क्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भप्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबलैर् बहुभिः परिवारितो तत्र गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वह संशयो युधि
तदा शेषायुधैः सर्वैः असुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुंभ निशुंभ सेनानी धूम्रलोचन वधो नाम षष्ठोऽध्यायः। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुंभ निशुंभ सेनानी धूम्रलोचन वधो नाम षष्ठोऽध्यायः। तो इस प्रकार से छठा अध्याय तो हो गया। अब हम 7वें अध्याय